तस्य श्री सुब्रह्मण्य षोडशनामस्तोत्र महामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्टसिद्ध्यर्थे जपे विनियोगः षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकं पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्मृतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमः प्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तः तारकारिः स्मृतो दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि यो जपेद्भक्तिसंयुतः बृहस्पतिसमो भूत्वा तेजसा ब्रह्मणं समः कन्यार्थी लभते कन्यां ज्ञानार्थी ज्ञानमाप्नुयात् विद्यार्थी लभते विद्यां धनार्थी धनमश्नुते यद्यत् प्रार्थयते मर्त्यः तत्सर्वं लभते ध्रुवम् यद्यत् प्रार्थयते मर्त्यः तत्सर्वं लभते ध्रुवम् तत्सर्वं लभते ध्रुवम्।